तत्र अजंत पुल्लिंग प्रकरणे अजंत शब्दानां निरूपण प्रसंगे भगवान पाणिनिः सूत्रं तावत् करोति अर्थवत् धातुर प्रत्यय प्रातिपदिकम् इत्याकारकं सूत्रं तस्य सूत्रस्यैव अभिप्रायः यत् प्रातिपदिक संज्ञाम् उद्दिश्य प्रातिपदिकञ्च उद्दिश्य प्रत्ययाः विधीयमानाः सन्ति। यतो हि ज्ञा प्रातिपदिकात् इत्याकारकं सूत्रम् अधिकारसूत्रम् एतस्य सूत्रस्य ज्ञा प्रातिपदिकात् इति सूत्रस्य उत्तरोत्तरं विनियोगः भवति। तस्मात् स्वादि प्रत्ययानां विधानं प्रातिपदिकात् भवति। सौजस्मौट् इति सूत्रेण एते स्वादयः प्रातिपदिकात् आगच्छन्ति, किन्तु एतेषां प्रत्ययानां स्वादि प्रत्ययानां कस्तावदर्थः एवं भूतः अर्थः तावत् तत्र ग्रंथकारैः सूत्रकारैश्च अर्थः तावत् नैव निर्णीतः। प्रथमा विभक्तेः द्वितीया विभक्तेः एवञ्च विभक्तीनां कः अर्थः इति अर्थः तावत् निश्चितो नास्ति। तस्मिन् प्रकरणे यदि केषाञ्चित् प्रत्ययानाम् अर्थनिर्देशः न भवति, यथा तद्धित निरूपण प्रसंगे तद्धित प्रत्ययानां तत्रैव तत्तद् निरूपण प्रसंगे एव अर्थनिर्देशः आचार्यैः कृतः। तत्र भवः तत्र जातः, कस्माद् विभक्त्यन्ताद् भविष्यन्ति, कस्मिन् अर्थे भविष्यन्ति, एतत् सर्वं तत्तद् प्रत्ययस्य व्याख्यानावसरे एव अर्थनिर्देशः जातः। किन्तु स्वादि प्रत्ययानां व्याख्यान प्रसंगे आचार्यैः स्वादि प्रत्ययानां कस्तावदर्थः इति निर्णयः नैव कृतः। अतः अनिर्दिष्टार्थकाः प्रत्ययाः स्वार्थे भवन्ति इति अस्माकं सिद्धान्तः। तर्हि एते प्रत्ययाः स्वार्थिकाः न स्युः, विभक्ति संज्ञकानां स्वादि प्रत्ययानां स्वार्थिकत्वं न स्यात्, तदर्थं तत्तद् प्रत्ययानां तत्तद् विभक्तीनाम् अर्थनिर्देशनाय कारक प्रकरणम् आरब्धं वर्तते। तस्य प्रकरणस्य इदमेव उद्देश्यमासीत् यत् प्रत्ययानां विशेषेण तावद् अर्थनिर्देशः आगच्छेत्, विशेषेण तावद् अर्थनिर्देशः स्यात्। तस्मादेव एतत् प्रकरणं तावत् निर्दिष्टमस्ति। किन्तु भक्षितेऽपि लशुनेन शान्तो व्याधिः कारक प्रकरणम् आरब्धं, यतो हि प्रत्ययानां स्वार्थिकत्वं न स्यात्। आरब्धेऽपि प्रकरणे प्रत्ययानां स्वार्थिकत्वं कथं? पंचकं प्रातिपदिकार्थाः भवन्ति। स्वार्थः द्रव्यं लिंगं संख्या कारकम् इति धिया पंचकं प्रातिपदिकार्थाः भवन्ति। तर्हि कारकमपि प्रातिपदिकस्यैव अर्थः। बोलो क्यों बीच में आ जाते हैं? पढ़ाने में डिस्टर्ब कर रहे हैं। तो प्रातिपदिकस्य अर्थः प्रातिपदिक पदजन्य विषयीभूताः अर्थाः के भवन्ति? स्वार्थः द्रव्यञ्च लिङ्गञ्च संख्याकारकमेव च अमी पंचैव नामार्थाः त्रयः केषाञ्चिदग्रमाः एकं द्विकं त्रिकं चातिति रीत्या प्रातिपदिकस्य यावन्तोऽपि अर्थाः सिद्धान्तसिद्धाः भवन्ति। तर्हि यदि कारकमपि कर्मकारकं करणकारकं संप्रदानकारकं सर्वं तावत् कारकं प्रातिपदिकस्यैव अर्थः, तर्हि यदि प्रातिपदिकस्य अर्थः तर्हि प्रातिपदिकाद् विभक्तिः आगच्छति। यः अर्थः प्रातिपदिकस्य तस्मिन्नेव अर्थे विभक्तिश्चेदागच्छति, स एव अर्थः विभक्त्यर्थश्चेत् तदा पुनः प्रत्ययानां स्वार्थिकत्वम् आपतति। भक्षितेऽपि लशुनेन शान्तो व्याधिः इति धिया किमस्ति अपूर्वमर्थः एतस्य प्रकरणस्य या एतस्या विभक्ते। तदा समर्थसूत्रभाष्यं यदा वयं स्मरामः, यत् समर्थसूत्रभाष्ये भगवता भाष्यकारेण उक्तं यद् विभक्तीनां न केवलं कर्म करणं वा संप्रदानम् अधिकरणं वा अर्थः, अपि तु विभक्तीनां सम्बन्धोऽप्यर्थः। स च सम्बन्धः क्रियाकारक मूलकः क्रियाकारक भावरूपः। तर्हि क्रियाकारक भावरूपः विभक्त्यर्थः संसर्गः सर्वत्र भासते। यथा कटं करोति इत्यत्र
कटपदोत्तर द्वितीयायाः न केवलं कर्म अर्थः अपितु क्रियाकारक भाव संबंधोप्यर्थः। क्रियाकारक भाव संबंधः न प्रातिपदिक प्रयोज्य न वा प्रकृत्या अयम् अर्थः आगच्छति। अतः प्रकृत्यातिरिक्त अर्थस्य सत्वात् स्वादि प्रत्ययानां स्वार्थिकत्वं नैव आगच्छति इति सिद्धान्तः भाष्यकृता सिद्धान्तितो वर्तते। तत्र शेखरग्रन्थे नागेशभट्टः सर्वप्रथमं प्रतिजानीते, प्रतिज्ञां करोति। सः इदानीं कथयति सौजसमौट इति सूत्रेण विहित स्वादीनाम् अर्थविशेष व्यवस्थां दर्शयितुम् आह प्रातिपदिकार्थेति। स्वयमेव नागेशभट्टः एवं वदति सौजसमौट इति लम्बायमानं सूत्रं तेन सूत्रेण विहिताः स्वादयः प्रत्ययाः तेषां स्वादिप्रत्ययानाम् अर्थविशेषः का तादृशीं व्यवस्थां व्यवस्थापयितुम् इदानीम् एतत् प्रकरणम् आरब्धम्। आरब्धे प्रकरणे तस्य प्रकरणस्य सर्वप्रथमम् आदिमं सूत्रं प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति अस्य प्रकरणस्य आदिमं सूत्रं प्रथमं सूत्रं। तर्हि यदि एतस्य प्रकरणस्य इदं प्रथमं सूत्रं तस्मात् आगच्छति प्रातिपदिकार्थे प्रथमा। यदि प्रातिपदिकार्थे प्रथमा तर्हि प्रातिपदिकार्थः किं वा व्याकरणसिद्धान्तप्रसिद्धः अर्थः प्रातिपदिकार्थः गृहीतव्यः। आहोसित् कश्चित् पारिभाषिकः प्रातिपदिकार्थः गृहीतव्यः। एतत् सर्वोऽपि विचारः अग्रे आगमिष्यति। किन्तु प्रातिपदिकार्थनिरूपणात् प्राग् पक्षद्वयं व्यवस्थापयितुम् इच्छति आचार्यः। नागेशभट्टात् प्राक् केचन आचार्याः बभूवुः यत् प्रथमा विभक्तिः कारक विभक्तिः अस्ति न वा। विभक्त्यर्थः प्रथमान्तार्थः कारकम् अस्ति न वा। यथा द्वितीया विभक्तिः कारक विभक्तिः, तृतीया विभक्तिः यथा कारक विभक्तिः, तथैव प्रथमा विभक्तिः प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे इति सूत्रेण जायमाना इयं विभक्तिः प्रथमा विभक्तिः कारक विभक्तिः अस्ति न वा। एतया विभक्त्या तावत् कारकमिति अर्थः आगच्छति न वा। तर्हि प्राचीनाः वदन्ति स्म यत् प्रथमा विभक्तेः कारक विभक्तित्वं नास्ति। प्रथमा विभक्तिः कारक विभक्तिः नास्ति। यतोहि प्रथमा विभक्तिः क्रियाम् उपजीव्य नैव आगच्छति। क्रियायोगे इयं विभक्तिः नैव आगच्छति। यथा कटं करोति इत्यत्र द्वितीया विभक्तिः। यदि क्रियधात्वर्थः उत्पत्त्यनुकूलव्यापारः नो चेत् तदा कर्मसंज्ञा नैव भविष्यति। यतोहि कर्मसंज्ञा क्रियायोगे भवति, कर्तुः क्रियया। अतः क्रियायाः आवश्यकत्वं कर्मसंज्ञायाम् अपेक्षितम् आवश्यकत्वमस्ति। किन्तु प्रथमा विभक्तेः उत्पत्तौ क्रियायाः आवश्यकता नास्ति इति प्राचीनाः वदन्ति। अतः क्रियायोगे क्रियासंसर्गे क्रियायाः सत्त्वे इयं विभक्तिः नैव आगच्छति। वृक्षः रामः चैत्रः क्रियायाः आवश्यकता एव नास्ति। पचति कल्पं पचति रूपम् इत्यादिषु अग्रेबणम् इत्यादिषु स्थलेषु क्रियायाः असत्त्वेपि क्रियायोगाभावेपि इयं विभक्तिः आगता वर्तते। यदि आगता वर्तते तर्हि प्रथमा विभक्तिः क्रियायोगं विनैव आगच्छति। तस्मात् इयं विभक्तिः कारक विभक्तिः नास्ति। कारकं नैव प्रतिपादयति, कारक संज्ञाम् उपजीव्य नैव भवति। यथा कर्म संज्ञा कारकम् उपजीव्य भवति, करण संज्ञा कारकम् उपजीव्य भवति। किंच द्वितीया विभक्तिः कर्म संज्ञाम् उपजीव्य आगच्छति, तृतीया विभक्तिः करणम् उपजीव्य आगच्छति। तर्हि अत्र प्रथमा विभक्तिः एतादृशी नास्ति, तादृशी नास्ति। संज्ञाम् उपजीव्य नैव आगच्छति। तर्हि कारकस्यापि अधिकारः अत्र सूत्रे नास्ति। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे इत्यस्मिन् सूत्रे कारके इत्याकारकं यदि अधिकारसूत्रं तत्सूत्रम् अत्र नागच्छति। अतः कारकम् उपजीव्य कारकाधिकारे जायमाना या काचित् विशेष संज्ञा तादृशीं संज्ञाम् उपजीव्य इयं विभक्तिः नैव आगच्छति। अतः इयं विभक्तिः कारक विभक्तिः नास्ति। प्राचीनानाम् एतादृशी प्रथितिः आसीत्, प्रसिद्धिः आसीत्। तां प्रसिद्धिं खण्डयितुम् इदानीं नागेशभट्टः उपक्रमते, उपस्थापयति यत् प्राचीनैः यत् कुत्रचित् एवं प्रतिज्ञातं यदि इयं विभक्तिः कारक विभक्तिर् अस्त्येव नहीं,
क्रियाम आश्रित्य इयं विभक्ति नैव आगच्छति। एतस्य विभक्त्यर्थस्य क्रियायां संसर्गो नास्ति। अतः क्रियायोगस्य अभावात् इयं विभक्ति कारक विभक्तिर्नास्ति। एतादृशं मतं केषाञ्चित् वैयाकरणानां यदस्ति तन्मतम् इदानीं खण्डयति। भगवान् नागेशः किं कथयति? नागेशः कथयति इदमपि सूत्रं क्रियायोगे एव प्रवर्तते इति नागेशस्य इयं पंक्तिः। इदमपि सूत्रम् अपिना किम् आगच्छति? इदं पदेन प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे इत्याकारकं सूत्रम् क्रियायोगे एव प्रवर्तते। अपिना यथा कर्मणि द्वितीया इदं सूत्रं क्रियायोगे प्रवर्तते। कारकाधिकारस्थ विशेष संज्ञाम् उपजीव्य यथा कर्मणि द्वितीया क्रियायोगे प्रवर्तते। कारकाधिकारीय संज्ञाम् उपजीव्य यथा कर्तृकर्णयोस्तृतीया विभक्तिः क्रियायोगे प्रवर्तते। तथैव इयमपि विभक्तिः इदमपि सूत्रं क्रियायोगे एव प्रवर्तते। तस्मात् प्रातिपदिकार्थे जायमाना विभक्ति कारक विभक्ति वैसद्येन निरूपयति। तर्हि सर्वप्रथमम् इदङ्गेयम् इदमपि सूत्रं क्रियायोगे एव प्रवर्तते। तर्हि इदमपि सूत्रं क्रियायोगे एव प्रवर्तते इति वाक्ये एवं गेयं प्रायेण इदमपि सूत्रं क्रियायोगे एव प्रवर्तते इति वक्तव्यम्। अत्र प्रायेण इति शेषः कर्तव्यः। प्रायेण इदमपि सूत्रं क्रियायोगे प्रवर्तते, क्वचित् क्रियायोगाभावेपि प्रवर्तते, तस्मान् नक्षते। यथा पचति कल्पं पचति रूपम् अग्रे बलम् इत्यादिषु स्थले क्रियायाः योगाभावेपि क्रियाध्याहारस्यापि तत्र आवश्यकता नास्ति। क्रियायाः योगाभावेपि शब्दतः अर्थतः क्रियायाः योगाभावे पचति कल्पं पचति रूपम् इत्यत्र प्रथमा विभक्ति आगच्छति। तत्र क्रियायाः अध्याहारः कस्याश्चित् क्रियायाः योगः शब्दतः अर्थतः नापेक्षितः, तत्रापि प्रथमा विभक्ति आगच्छति। यदि केवलम् एवम् अस्माभिः क्रियते यत् क्रियायोगे एव प्रवर्तते तदा पचति रूपम् इत्यत्र प्रथमा नैव आगमिष्यति। अतः पचति रूपम् इत्यत्र प्रथमा विभक्ति सिद्ध्यर्थम् अत्र प्रायेण इति पदं योज्यम्। यदि प्रायेण इदं पदं योज्यते तदा प्रायेण इदमपि सूत्रं क्रियायोगे प्रवर्तते इति वाक्यस्य अयम् अभिप्रायो भवति। तर्हि क्वचित् क्रियायोगाभावेपि प्रथमा विभक्ति आगच्छति, यथा पचति कल्पं पचति रूपम् अग्रे बलम् इत्यादि। तर्हि इदम् आगतं यत् क्रियायोगे एव प्रवर्तते। अपि न यथा तानि सूत्राणि प्रवर्तन्ते क्रियायोगे कर्म द्वितीयादि विधायकानि सूत्राणि तथैव प्रथमा विधायकं सूत्रमपि क्रियायोगे प्रवर्तते इति निरूपितं जातम्। अनन्तरं नागेशः कथयितुमिच्छति यत् वृक्षः प्लक्षः चैत्रः इत्यत्र क्रिया न दृश्यते। क्रियायोगः अत्र शब्दतः क्रियायोगः नास्ति। शब्देन तत्र काचिदपि क्रिया नैव प्रतिपाद्यते, तत्रापि प्रथमा दृश्यते व्यभिचारः। चैत्रः इत्यत्र क्रियायाः अभावः, शब्दतः काचित् क्रिया तत्र प्रयुक्ता नास्ति। यत् प्रयोज्यः कश्चन व्यापारः फलं वा अर्थस्य, तर्हि क्रियायाः प्रयोगाभावेपि चैत्रः इत्यत्र विभक्तिः दृश्यते। कथं भवद्भिः प्रतिज्ञा क्रियते इदमपि सूत्रं क्रियायोगे एव प्रवर्तते इति व्यभिचाराशङ्कां मनसि कृत्य अग्रे नागेशः कथयति अन्ततः इत्यस्य अर्थः तत्तद् विशेषक्रियाशून्ये विशेषक्रियायाः अभावे पचति गच्छति पठति इत्यादि याः विशेषक्रियाः भवन्ति तस्याः क्रियायाः अन्ततः मने अभावे शून्ये विशेषक्रियाशून्ये सर्वत्र अस्ति क्रियायाः सर्वत्र सत्वात्। यत्र काचित् क्रिया क्वचिदपि काचित् क्रिया न दृश्यते तत्र अस्ति भवति इत्यादि क्रियायाः अध्याहारः क्रियते इति भाष्यकारस्य सिद्धान्तः। अस्ति भवन्ति परः इत्यादि भाष्यं वर्तते। अतः एतद् भाष्यानुरोधेन तत्र चैत्रः इत्युक्ते अस्ति क्रियायाः अध्याहारः। तस्मात् चैत्रः इत्यत्र चैत्र इत्याकारक प्रातिपदिकात् या विभक्तिः दृश्यते प्रथमा विभक्तिः सा विभक्तिः अस्ति पदोपस्थाप्य या क्रिया तां क्रियाम् आश्रित्यैव वर्तते तस्यां क्रियायां योगः प्रथमान्तार्थस्य प्रथमा विभक्त्यर्थस्य स्थिति। तस्मात् तत्र क्रियायोगस्य सत्वात् तत्र एवं व्यभिचारः दर्शयितुं न शक्यः यत् चैत्रः इत्युक्ते क्रिया नास्ति किन्तु क्रियायोगाभावे भी प्रथमा एवं भूतः व्यभिचारः दर्शयितुं न शक्यः। तत्रापि अन्ततः विशेषक्रियायाः अभावे अस्ति इत्यादि क्रियायाः अध्याहारः सर्वत्र क्रियते इति नियमः।
तर्हि वृक्षः प्रक्षः चैत्रः इत्यादिषु स्थलेषु सर्वत्र क्रियायाः अध्याहारः भवितुमर्हति, तस्मात् क्रियायोगे इदं सूत्रं प्रवर्तते। तर्हि नागेशभट्टेन कारकप्रकरणे यद् वाक्यं प्रयुक्तम् इदमपि सूत्रं क्रियायोगे एव प्रवर्तते, अन्ततः अस्ति क्रियायाः सर्वत्र सत्वात्, तस्मात् एतत् सिद्धं यद् इदं सूत्रं क्रियायोगे क्रियायाः सत्त्वे प्रवर्तते। किंतु कस्यचित् सूत्रस्य प्रवृत्तिः यदि क्रियायोगे जायते तदा तत्सत्त्वे क्रियायोगसत्त्वे यदि विभक्ति आगच्छति तदा कथं कारकविभक्ति वक्तुं शक्यते? यदि चैत्रः इत्यत्र प्रथमा अस्ति क्रियायोगे जायते, मैत्रः इत्यत्र प्रथमा पठति क्रियायोगे जायते, वृक्षः इत्यत्र प्रथमा अस्ति क्रियायोगे जायते, तर्हि केवलं प्रथमा विभक्ति यदि क्रियायोगे भवति तर्हि कथम इयं विभक्तिः कारकविभक्तिः, किं कथं भूतं कारकं कीदृशं कारकं प्रतिपादयति इयं विभक्तिः, एवञ्च क्रियायाम् अन्वयः कथम् एतस्याः विभक्तेः या एतस्य विभक्त्यर्थस्य क्रियायां संसारः कथं भवति इति इत्यपि विचारः नागेशेन क्रियते। यतोहि यदि चैत्रः अस्ति, चैत्रः पचति इत्यादिषु वाक्येषु यदि चैत्र पदोत्तर प्रथमा विभक्त्यर्थस्य पच धातु उपस्थाप्य क्रियायां कथं योगः, यदि क्रियायां योगः नास्ति तर्हि क्रियायोगाभावे एतस्या विभक्तेः या एतस्य विभक्त्यर्थस्य कारकत्वं कथं सिद्ध्यति, एतत् सर्वं प्रतिपादयितुं नागेशः अग्रे कथयति। प्रथमं प्रतिज्ञातम् इदं सूत्रं क्रियायोगे विशेषक्रियाशून्ये अस्ति क्रियायाः भौतिक्क्रियायाः अध्याहारः कर्तव्यः। तर्हि नागेशः अग्रे कथयति यत् द्वितीयं वाक्यम् आख्यातार्थकर्त्रादिना अभेदान्वयेन तद्द्वारकः क्रियायोगो बोध्यः इति पंक्तिः नागेशस्य। आख्यातार्थकर्तृद्वारा प्रथमान्तार्थस्य क्रियायाम् अन्वयः अभेदेन, तर्हि आख्यातार्थकर्तृद्वारकः प्रथमान्तार्थस्य प्रथमा विभक्त्यर्थस्य वा क्रियायां योगो बोध्यः। तर्हि यथा चैत्रः पचति इति वाक्यं, चैत्रः पचति इत्यत्र चैत्रपदोत्तर या प्रथमा विभक्तिः सुविभक्तिः तस्याः अर्थः कः? यतोहि प्रातिपदिकार्थे इयं विभक्ति आगता, तर्हि विभक्तेः अर्थः प्रातिपदिकार्थः, तस्य प्रातिपदिकार्थस्य क्रियायां पच धातु उपस्थाप्य व्यापारे विक्लित्यनुकूल व्यापारे कथम अन्वयः? तर्हि नागेशः कथयति आख्यातार्थ कर्त्रादिना अभेदान्वयेन तद्द्वारकः क्रियायोगो बोध्यः। तर्हि आख्यातार्थः चैत्रः पचति इत्यत्र आख्यातेन किमुच्यते? पचति इत्यत्र यत् तिप् प्रत्ययः वर्तते सः प्रत्ययः आख्यात पदेन बोध्यः। तर्हि आख्यातं क्वचित् आख्यातेन प्रत्ययः उच्यते, क्वचित् आख्यातेन तिङन्तम् उच्यते। तर्हि आख्यातम् इति पदेन यदि पचति तथा तद्घटकीभूतः यः प्रत्ययः तिप् प्रत्ययः, अतएव क्वचित् टीकायां लिखितं घटकेन प्रत्यार्थेन, यतोहि आख्यातपदेन कस्य ग्रहणम्? आख्यातपदेन तिङन्तस्य ग्रहणं। तर्हि चैत्रः पचति इत्यादौ आख्यातेन पचति इत्यस्य ग्रहणं तद् घटकीभूतः घटकतया प्रविष्टः प्रत्ययः तिप् प्रत्ययः, तस्य अर्थः कः? कर्ता। तर्हि तिप् प्रत्ययस्य अर्थः कर्ता। कथं? लः कर्मणि च भावे चाकर्मकेभ्यः लकाराः सकर्मकेभ्यः धातुभ्यः कर्तरि आगच्छन्ति, लकाराः कर्मणि वा आगच्छन्ति, अकर्मकेभ्यः धातुभ्यः भावे कर्तरि वा भवन्ति। तर्हि पच धातुः सकर्मको धातु, तर्हि सकर्मकेभ्यः धातुभ्यः पच धातुभ्यः अयं प्रत्ययः तिप् प्रत्ययः आगतः, कस्मिन् अर्थे? कर्तरि आगतः। अतः यस्मिन् अर्थे यः प्रत्ययः आगतः तस्य प्रत्ययस्य स एव अर्थः। अतः आख्यातस्य पचति घटकस्य तिप् प्रत्ययस्य अर्थः कर्ता। तर्हि आख्यातार्थ कर्तरि चैत्रस्य प्रथमान्तार्थस्य चैत्रस्य या प्रथमा विभक्त्यर्थस्य चैत्रस्य, यतोहि प्रातिपदिकार्थे विभक्तिः आगता और प्रकृतेः यः अर्थः स एव सुविभक्तेः अर्थः। अतः यः चैत्ररूपः अर्थः तस्य अर्थस्य आख्यातार्थकर्तरि अभेदेन अन्वयः। यतोहि तिप् प्रत्ययेन यः कर्ता अर्थः आगतः सः कर्तृत्वेन आगतः। चैत्र पदोत्तर सुविभक्त्या
सुप्रत्ययेन यः अर्थः आगतः चैत्ररूपः प्रातिपदिकार्थः सः चैत्रत्वेन आगतः। चैत्रत्वेन आगतः यः चैत्ररूपः कर्ता सः विशेषकर्ता। कर्तृत्वेन आगतः आख्यात प्रत्ययेन यः कर्तृत्व विशिष्ट कर्तृरूपः अर्थः सः सामान्यः अर्थः। सामान्य विशेषयोर अभेदान्वयः। तर्हि आख्यातार्थः कर्ता सामान्यभूतः अर्थः। चैत्रपदोत्तर प्रथमा विभक्तेः अर्थः यः चैत्ररूपः अर्थः सः विशेषरूपः अर्थः। सामान्येन कर्ता सः विशेषस्य चैत्रस्य चैत्ररूपस्य अर्थस्य प्रथमा विभक्त्यर्थस्य अभेदेन अन्वयः। तस्मात् चैत्रः ति इत्यस्य अर्थः चैत्राभिन्न कर्ता। कर्ता इत्यस्य अर्थः आश्रयः। तर्हि चैत्राभिन्नः यः कर्ता। तर्हि चैत्रस्य आख्यातार्थ कर्त्राशः अभेदान्वयः। चैत्राभिन्नः कर्ता अर्थात चैत्र पदार्थस्य आख्यातार्थ कर्तृपदार्थेन साकं कश्चन भेदो नास्ति। अभेदः यदि अभेदः तर्हि यदि आख्यातार्थ कर्तुः वृत्तित्व संबंधेन क्रियायाम् अन्वयः पाके अन्वयः च कर्तृवृत्तिपाकः कर्तृवृत्तिव्यापारः। तो यदि आख्यातार्थस्य कर्तुः वृत्तित्व संबंधेन पच धातु उपस्थाप्य व्यापारे अन्वयः तर्हि तत्र अभेदान्वयी यः प्रथमा विभक्त्यर्थः तस्यापि अन्वयः क्रियायामेव। यतो हि अनयोः आख्यातार्थ प्रातिपदिकार्थयोर मध्ये कश्चन भेदः नास्ति। अभेदान्वयः यदि अभेदान्वयः तर्हि आख्यातार्थ कर्तृद्वारा प्रथमान्तार्थः आख्यातार्थ कर्तरि अन्वितो भवति। तत्र तद्वारा क्रियायां पाकक्रियायां यथा आख्यातार्थ कर्तुः अन्वयः तथैव तद्वारा प्रथमान्तार्थस्यापि प्रथमा विभक्त्यर्थस्य आख्यातार्थ कर्तृद्वारा पच धातु उपस्थाप्य व्यापारे अन्वयः। तथा च चैत्राभिन्न कर्तृवृत्ति विक्लित्य अनुकूलः वर्तमान कालिकः व्यापारः एवं भूतः शाब्दबोधः चैत्रः पचति इत्यस्यागच्छति। तर्हि प्रथमान्तार्थस्य अन्वयः आख्यातार्थकर्तृद्वारा अभेदेन आख्यातार्थकर्तृद्वारा पाकक्रियायाम् अन्वयो जातः। अतः क्रियायोगः आगतः। क्रियायोगः साक्षात् परंपरा साधारणः क्रियायोगः कारकस्य प्रयोजकः। कारक प्रयोजकः यः क्रियायोगः सः साक्षादपि ग्राह्यः परंपरयापि ग्राह्यः। कर्मादिषु स्थलेषु साक्षात् क्रियायोगः अधिकरणादि स्थलेषु परंपरया क्रियायोगः परंपरया क्रियायोगोऽपि कारक प्रयोजकः साक्षात् क्रियायोगोऽपि कारक प्रयोजकः इति बहुत्र तावत् एवं भूतः लेखः अस्माभिः प्राप्यते। तत्रापि विचारः बहु वर्तते परंपरास्थलेषु, किन्तु तत्सर्वं परित्यज्य मूलग्रन्थे किं लिखितम् इदानीं विचारम् उपस्थापयामि। तर्हि आख्यातार्थकर्तृद्वारा प्रथमा विभक्त्यर्थस्य अन्वयः तावद् क्रियायां जातः। यदि क्रियायां जातः तर्हि प्रथमान्तार्थस्य क्रियायाम् अन्वयो जातः। एतद् रीत्या प्रथमा विभक्तेः कारकविभक्तित्वम् आगतम् इति नागेशेन उक्तम्। अतएव नागेशभट्टः कथयति आख्यातार्थकर्त्रादिना सह अभेदान्वयेन तद्द्वारकः क्रियायोगो बोध्यः। अर्थ आख्यातार्थकर्तृद्वारकः प्रथमान्तार्थस्य क्रियायोगो बोध्यः। एवञ्च प्रथमान्तार्थस्यापि यथा आख्यातार्थः कर्ता तिवर्तः कर्ता क्रियाजनकः तथैव तत्र अभेदान्वयी यः प्रथमान्तार्थः प्रथमाविभक्त्यर्थः वा सोऽपि क्रियाजनकः। यतो हि अनयोर्मध्ये कश्चन भेदः नास्ति। यदि कर्ता क्रियां जनयति तर्हि तत्र अभेदान्वयी यः चैत्रः सोऽपि क्रियां जनयति। अतः पाकक्रियाजनकत्वं यदि आख्यातार्थ कर्तुः तर्हि पाकक्रियाजनकत्वं तत्र अभेदान्वयिनः प्रथमान्तार्थस्यापि। अतः प्रथमान्तार्थे प्रथमा विभक्त्यर्थे वा पाकक्रियाजनकत्वेन कारकत्वं सुतरां सिद्ध्यति। अतः कारकार्थ प्रतिपादकत्वेन इयं विभक्तिः कारकविभक्तिः इति सुतरां सिद्धा। तर्हि प्रथमान्तार्थस्यापि क्रियाजनकत्वात् अस्याः कारकविभक्तित्वम् इति व्यवहारः भाष्ये आगतः। कुत्रचित् भाष्ये आगतः नागेशः कथयति यत् प्रथमान्तार्थस्यापि क्रियाजनकत्वात् अस्याः कारकविभक्तित्वेन भाष्ये व्यवहारः। अस्याः मने प्रथमा विभक्ति प्रथमान्तार्थस्यापि क्रियाजनकत्वात् अस्याः प्रथमा विभक्तेः कारकविभक्तित्वं भाष्ये व्यवहारः इति पंक्तिः। तर्हि अस्याः प्रथमा विभक्ते भाष्ये कारक विभक्तित्वेन व्यवहारः। यतो हि क्रियाजनकत्वात्। यथा सामान्यः कर्ता
तिवर्थः कर्ता क्रियाजनकः तत्र अभेदान्वयी प्रथमान्तार्थः प्रथमा विभक्त्यर्थोऽपि क्रियाजनकः इति धिया क्रियाजनकत्वेन कारक विभक्तित्वमिति व्यवहारः कारकत्वं प्रथमान्तार्थस्य प्रथमा विभक्तेर्वा व्यवहारः भाष्ये आगतः। कुत्र भाष्ये आगतः? भगवता भाष्यकारेण अनिभीत सूत्र निरूपण प्रसंगे अनिभीताधिकार निरूपण प्रसंगे प्रथमान्तार्थस्य चर्चा कृता एवंच सहयुक्ते अप्रधानेति सूत्रे भाष्येपि प्रथमान्तार्थस्य प्रथमा विभक्त्यर्थस्य वा कारक विभक्तित्वमिति चर्चा तत्र भाष्ये आगता। तत्र कथं तद्भाष्यम् अहम् इदानीम् उपस्थापयामि। तर्हि महाभाष्यकारेण सहयुक्ते अप्रधाने इत्यस्मिन् सूत्रे भाष्यकृता प्रश्नं सहार्थयोगे अप्रधाने तृतीया भवति। सहार्थयोगे सति सहार्थस्य योगे अप्रधानीभूत पदार्थवाचकं यत् किमपि प्रातिपदिकं तस्मात् प्रातिपदिकात् तृतीया आगच्छति। यथा पुत्रेण सह पिता आगतः। पुत्रेण सह पिता आगतः इत्यत्र अत्र साक्षात् सहार्थयोगः सहार्थयोगे पुत्रपदार्थः सहार्थेन तावत् सहार्थः कश्चित् सम्बन्धः तत्सम्बन्धेन तावत् अन्वितो भवति। एवंच सहार्थयोगे सति अप्रधानीभूतः यः अर्थः पुत्रस्य पुत्रभूतः अर्थः तदर्थवाचकं यत् पुत्रित्याकारकं प्रातिपदिकं तस्मात् प्रातिपदिकात् तृतीया आगच्छति। एवंच साक्षात् क्रियान्वय्यः पितृपदार्थः कर्तृत्वेन साक्षात् क्रियान्वय्यः पितृपदार्थः तादृशे प्रधानीभूतार्थवाचकं यत् प्रातिपदिकं पितृत्याकारकं प्रातिपदिकं तस्मात् प्रातिपदिकात् तत्र प्रथमा आगच्छति। अप्रधानीभूतः यः अर्थः सहार्थ अन्वयी अप्रधानीभूतः क्रियायां साक्षात् अनन्वयी यः अप्रधानीभूतः अर्थः पुत्रपदार्थः तदर्थवाचकं यत् प्रातिपदिकं तस्मात् प्रातिपदिकात् तृतीया आगच्छति। अतः अप्रधाने ग्रहणम् एतदर्थमेव कृतं यत् प्रधाने तृतीया विभक्तिः न स्यात्। यदि सहयुक्ते अप्रधाने इत्यस्मिन् सूत्रे अप्रधाने ग्रहणं न क्रियते तदा प्रधानेपि तृतीयापत्तिः प्रधाने अर्थे तृतीया न स्यात् पितृपदार्थे तृतीया न स्यात् तस्मादेव सूत्रे अप्रधाने इति ग्रहणं कृतं वर्तते इति भाष्यकृता आदौ प्रतिपादितं। तदनन्तरं भाष्यकृता उक्तं नैतत् प्रयोजनम् अप्रधाने ग्रहणस्य इदं प्रयोजनं नास्ति। कथं? पुत्रेण सह आगता देवदत्ता अस्माभिः उच्यते पिता इति भाष्यकृता उक्तं देवदत्ता पुत्रेण सह आगता पिता इत्यत्र पितृशब्दात् तत्र तृतीया नैव आगमिष्यति अप्रधानग्रहणाभावे। यदि सहयुक्ते अप्रधाने इत्यस्मिन् सूत्रे अप्रधाने इति पदं न दीयते न ग्रहणं क्रियते तदा तत्रापि पितृपदात् तावत् तृतीया नैव आगमिष्यति। कथं नागमिष्यति? कथं नागमिष्यति? यत् अप्रधानग्रहणाभावे पितृपदात् प्रथमा प्राप्ता। कथम? आगतः इत्यत्र कर्तरि अक्ता प्रत्ययः तेन प्रत्ययेन इदानीं कर्तृत्वमुक्तं तेन सा तथैव सहार्थसम्बन्धस्य सम्बन्धभूतस्य विशेषस्य सम्बन्धस्य योगः पितृपदार्थेन सा। तो यथा सहार्थयोगः पुत्रेण पुत्रपदार्थेन तथैव सहार्थयोगः पितृपदार्थेन। अतः उभयोः पिता पुत्र पदार्थयोर्मध्ये सहार्थः वर्तते। अतः यदि साहित्यं वर्तते साहित्यं यदि उभयत्र वर्तते तर्हि अप्रधानपदाभावे पितृपदात् तृतीया प्राप्ता। तर्हि पितृपदात् तृतीया प्राप्ता एवंच पितृपदात् प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमापि प्राप्ता। तर्हि तत्र भगवान् भाष्यकारः कथयति अत्र अप्रधाने इति पदं न देयं तृतीया न भविष्यति। कथम्? उपपदविभक्ते कारकविभक्तिर्बलीयसी इति भाष्यकृता उक्तम्। उपपदविभक्ते कारकविभक्तेर्बलीयस्त्वात् अत्र प्रथमा भविष्यति तृतीया नैव भविष्यति। तस्मात् अप्रधाने इत्याकारकं पदं भगवान् भाष्यकारः प्रत्याचष्टे। एवंच उपपदविभक्ते कारकविभक्तिर्बलीयसी तर्हि प्रथमा विभक्तिः कारकविभक्तिः तस्मात् तृतीया विभक्तिः उपपदविभक्तिः। यतो हि पुत्रपदेन सहयुक्ते अप्रधाने तृतीया सह इत्याकारकं पदं पदार्थं वा उपजीव्य तृतीया भवति। अतः क्रियाकारक भाव संबंधेतर संबंध प्रतिपादिका विभक्ति उपपदविभक्ति क्रियाकारक भाव संबंध प्रतिपादिका विभक्ति ही कारक विभक्ति। तरी क्रियाकारक भाव संबंधेतर संबंध प्रतिपादिका। तरी
यह अत्र पुत्रेण सह आगतः पिता इत्यत्र पुत्रेण इत्यस्य यह संबंधः वर्तते सः संबंधः क्रियाकारक भाव संबंधः नास्ति। क्रियाकारक भाव संबंधेतर संबंधः पितृपदार्थस्य आगमन क्रियायां यह संसर्गः सः संसर्गः क्रियाकारक भाव संबंधः क्रियाकारक भाव संबंधम आधारीकृत्य संबंधम उदरीकृत्य तत्र प्रथमा विभक्ति प्राप्ता। क्रियाकारक भाव संबंधेतर संबंधम आश्रित्य स्ववृत्ति क्रियात्वत्व आहोषित स्ववृत्ति क्रिया समानकालिक क्रियावत्व। तो स्ववृत्ति क्रिया समानकालिक क्रियावत्व संसर्गेण पुत्र पदार्थस्य अन्वय क्रियाकारक भाव कर्तृत्व संसर्गेण पितृपदार्थस्य आगमन क्रियायाम अन्वय। तर्हि कर्तृत्व संसर्गेण अथवा कर्तृत्व उपजीव्य क्रियाकारक भाव संसर्गेण पितृपदार्थस्य आगमन क्रियायाम अन्वयः स्वक्रिया स्ववृत्ति क्रिया समानकालिक क्रियावत्व संसर्गेण। क्योंकि स्ववृत्ति क्रिया समानकालिक क्रियावत्वम स्ववृत्ति गुण समानकालिक गुणवत्वम स्ववृत्ति द्रव्य समानकालिक द्रव्यवत्वम एव साहित्यम तादृशम साहित्यम अंगीकृत्य तादृशम संसर्गम अंगीकृत्य क्रियाकारक भाव संबंधेतर संबंधः स्ववृत्ति क्रिया समानकालिक क्रियावत्व रूपा संसर्गः तादृशम संसर्गम अंगीकृत्य जायमाना विभक्ति तृतीया विभक्ति उपपद विभक्ति क्रियाकारक भाव संसर्गम उपजी